ॐ गङ्गणपतये नमः श्रीगणेशस्तोत्र नमस्ते वक्रतुण्डाय भक्तरक्षकरूपिणे ब्रह्माकाराय देवाय ब्रह्मभूताय ते नमः मनोवागतिरूपाय मनोवारगम्यमूर्तये योगकाराय योगाय योगिने ते नमो नमः निराकाराय विघ्नेश भक्तविघ्ननिवारक शान्तिरूपाय सर्वत्र शान्तिदाय नमो नमः कारिणे ते नमो नमः सर्वपूज्याय सर्वाय नमः सर्वादिमूर्तये मायाविकारहीनाय मायिने मोहदायिने मायाधाराय मायाश्चालकाय नमो नमः अनन्तविभयायैवानन्तोद् पराक्रम अनन्तानहस्ताय सर्वसाक्षीन् नमस्तु ते वेदान्तगम्यरूपस्त्वं दृष्टवैभाग्यगौरवात् स्तुतिं कर्तुसमर्थानं वयं तव गजानन धन्यो नो जनको देव वयं विभो विद्याव्रतं तपो मन्त्रोऽस्माकं गणपदर्शनात् वरदश्चैकदन्तभक्तिं देहि दृढां त्वयि यया मायामयो मोहो नश्येद्वैव रदप्रभो स्वस्वकार्येषु सामर्थ्यं देहि देव गजानन यद्यच्छिच्छामहे तत्सफलं भवतु प्रभो एवमुक्त्वा पूजयन्त उपचारैरनेकषा प्रणेमुर्भक्तियुक्तास्तं सर्वमाञ्चा बभुविरे तत्साम्रवीदेवो भवतां यच्चिकीर्षितं तदेव सफलं सर्वं भविष्यति न संशयः